राम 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 सर्वेभ्यः शुभसायं। भजगोविंद पारायण अभ्यास कक्षार्थं हार्दं स्वागतं व्याहरामि। Welcome you all to the third class of Learn to Chant Bhajagobindam. गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं, नमामि भगवत्पादशङ्करं लोकशङ्करम्। So let us now start with the older shlokas, that is from 7 to 12, and then we will go to the new set of shlokas today. भज गोविंदं गोविंदं भज मूढ़मते। संप्राप्ते सन्निहिते काले, नहीं नहीं रक्षति डुक्रिंकरणे। अर्थमनर्थं भावय नित्यं, नास्ति ततः सुखलेशः सत्यं। पुत्रादपि धनभाजां भीतिः, सर्वत्रैषा विहिता रीतिः। बालस्तावत् क्रीडासक्तः, तरुणस्तावत् तरुणीसक्तः। वृद्धस्तावत् चिन्तासक्तः, परमे ब्रह्मणि कोऽपि न सक्तः। काते कान्ता कस्ते पुत्रः, संसारोऽयमतीव विचित्रः। कस्य त्वं कः कुत आयातः, तत्त्वं चिन्तय तदिह भ्रातः। सत्संगत्वे निस्संगत्वं, निस्संगत्वे निर्मोहत्वं। निर्मोहत्वे निश्चलतत्वं, निश्चलतत्वे जीवन्मुक्तिः। वयसि गते कः कामविकारः, शुष्के नीरे कः कासारः। क्षीणे वित्ते कः परिवारः, ज्ञाते तत्त्वे कः संसारः। मा कुरु धन जन यौवन गर्वं, हरति निमेषात् कालः सर्वं। मायामयमिदमखिलं हित्वा, ब्रह्मपदं त्वं प्रविश विदित्वा। We had completed till here in the last class. So let us continue with the next set of shlokas for today. Dinayaminyo sayam pratah, दीनयामिन्यौ सायं प्रातः। दीनयामिन्यौ सायं प्रातः। शिशिरवसन्तौ पुनरायातः। शिशिरवसन्तौ पुनरायातः। शिशिरवसन्तौ पुनरायातः। कालः क्रीडति गच्छत्यायुः, कालः क्रीडति गच्छत्यायुः। कालः क्रीडति गच्छत्यायुः। तदपि न मुञ्चत्याशावायुः। तदपि न मुञ्चत्याशावायुः। तदपि न मुञ्चत्याशावायुः। दिनयामिन्यौ सायं प्रातः,
शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः क्षन्तव्योऽस्मि तत्र प्रथमद्वितीय स्वरान् एकवारं दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः So till Dinayaminyau is what people tell that it was being written by Adi Shankara Bhagavad Padacharya, and later the verses which come have been told to composed by the Shishyas of Shankara Bhagavad Padacharya, the four main Shishyas, that is Trotakacharya, Sureshwaracharya, Astamaracharya and Padmapadacharya. It is just a story. We are not sure about who composed the rest of the shlokas or all the 34 shlokas. But this particular verse, Dvadasha Manjarika Abhirashesha, is prelude to those extra verses or the next set of verses which people tend to tell that were not composed by Bhagavad Gita. But that doesn't mean that the meanings are not profound or anything like that. Every single verse have been exactly the same way written, the way in which Shankara Bhagavad Pada has written all the verses, the first 12 verses and the next verses too. Okay. Dvadasha Manjarikabhirasheshah द्वादश मञ्जरिकाभिरशेषः द्वादश मञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः कथितो वैयाकरणस्यैषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्यानिपुणैः उपदेशो भूद्विद्यानिपुणैः
उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः श्रीमच्छङ्कर भगवच्चरणैः श्रीमच्छङ्कर भगवच्चरणैः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः द्वादशमञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्या निपुणैः श्रीमच्छङ्कर भगवच्चरणैः काते कान्ता धनगतचिन्ता काते कान्ता धनगतचिन्ता काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता वातुलकिन्तव नास्ति नियन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका त्रिजगति सज्जन संगतिरेका त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका भवति भवार्णवतरणे नौका भवति भवार्णवतरणे नौका काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका
त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका काते कान्ता धनगत चिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका काते कान्ता धनगत चिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका काते कान्ता धनगत चिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जन संगतिरेका भवति भवार्णवतरणे नौका जटिलो मुण्डीलुञ्चितकेशः जटिलो मुण्डीलुञ्चितकेशः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः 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 पश्यन्नपि न च पश्यति मूढः पश्यन्नपि न च पश्यति मूढः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः ह्युदरनिमित्तं बहुकृतवेषः ह्युदरनिमित्तं बहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः जटिलो मुण्डीलुञ्चितकेशः
काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः. There is a doubt for some people in this shloka. That is the third line. Pashyannapi nacha pashyati moodha. In some scripts it is Pashyannapi chana pashyati moodha. Both are right. It is just the reversing of two aksharas. So there is no problem in reciting both ways. Pashyannapi chana pashyati moodha or Pashyannapi nacha pashyati moodha. Both are right. There is no difference of meaning in it. Only the aksharas have been reversed, and Chando Bhanga will also not happen if these two are reversed. So we will go to the next. Angangalitam palitam mundam. अङ्गं गलितं पलितं मुण्डम् अङ्गं गलितं पलितं मुण्डम् दशनविहीनं जातं तुण्डं दशनविहीनं जातं तुण्डम् दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डं वृद्धो याति गृहीत्वा दण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम् तदपि न मुञ्चत्याशापिण्डम् तदपि न मुञ्चत्याशापिण्डम् अङ्गङ्गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् अङ्गं गलितं पलितं मुण्डम् दशनविहीनं जातं तुण्डम् अङ्गं गलितं पलितं मुण्डम् दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम् अङ्गङ्गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् अङ्गं गलितं पलितं मुण्डम् दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम् अङ्गं गलितं पलितं मुण्डम् दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम्. So in this, it's a very swarasyakara shloka. Dasanavihinam jatam tundam can also be told, but it is not as per the
pronunciation rules. But for getting the swarasya of the whole shloka, even that way it can be done. Angangalitam palitam mundam dashana vihinam jatam tundam. The may not be specifically told, or it can be pronounced. Let us follow one version of pronunciation. Agre vanhih prishthe bhanuhu. Agre vanhih prishthe bhanuhu. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Ratrau chubuka samarpita januhu. Ratrau chubuka samarpita januhu. Karatala bhikshastarutala Karatala bhikshastarutala vasaha. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Tadapi namunchatyasha pashaha. Tadapi namunchatyasha pashaha. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. Agre vanhih prishthe bhanuhu. Ratrau chubuka samarpita januhu. Karatala bhikshastarutala vasaha. Tadapi namunchatyasha pashaha. So even in here there is a pathabheda which is chibuka. For the word chubuka there is a pathabheda as chibuka. Both mean the same. There is no difference in the meaning. Only chu ukara becomes ikara, chibuka in some places. So we will follow the chubuka version only. Okay. Now let us let the panelists completely recite from 13th shloka, shloka by shloka, and once I will recite, we can go to the question answers. Can I start?
दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः द्वादश मञ्जरिकाभिरशेषः कथितौ वैयाकरणस्यैषः उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्कर भगवच्चरणैः। महोदय तत्र कथितौ नास्ति, कथितो इति अस्ति। अन्यदेकवारं वदतु शुभा महोदय। द्वादश मञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्कर भगवच्चरणैः। काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका। जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः अङ्गङ्गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम्। अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभिक्षस्तरुतनवासः तदपि न मुञ्चत्याशापाशः। धन्यवादाः। अहमेकवारं वदामि। दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः द्वादश मञ्जरिकाभिरशेषः कथितो वैयाकरणस्यैषः उपदेशो भूद्विद्यानिपुणैः श्रीमच्छङ्कर भगवच्चरणैः काते कान्ता धनगतचिन्ता वातुलकिन्तव नास्ति नियन्ता त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णवतरणे नौका जटिलो मुण्डीलुञ्चितकेशः काषायाम्बरबहुकृतवेषः पश्यन्नपि न च पश्यति मूढः ह्युदरनिमित्तं बहुकृतवेषः अङ्गङ्गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं
वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् अग्रे वह्निः पृष्ठे भानुः रात्रौ चुबुकसमर्पितजानुः करतलभिक्षस्तरुतलवासः तदपि न मुञ्चत्याशापाशः. I will let you know what the chandas is, whoever has asked this question. Vijay Lakshmi. Are there any other specific doubts regarding this? Regarding the script or pronunciation or anything? Please raise your hands. Ram Ram Ram. Uma ma'am, please speak. हरि ओम महोदय. Namaste. नमस्ते. Yes, any doubts? So that after the 12th one, that is Kate Kanta, one more is there, no? Shankara, this one is not in my book. Yes, ma. So that is why please follow the version which we have given you. Okay. But the version is where, sir? You can find it in the website. Okay, sir. Under course content, you can find it. This Okay. was. Rajaram. Ram Ram Guruji, in Shloka 18, the one he, it should be one he or one he. One he only. One ni, it's not he, no? One ni. One he. So the reason is that whenever nakara is joined with hakara, some people tend to tell it as vahnihi, which is not the right pronunciation here. It is one he. Na should come first in the pronunciation and then hakara. One he. That is the right pronunciation. Okay, Ram Ram. One he. Yes, one he. Next. Jayashri. Namaste, Mahodaya. Namaste. This shloka Dvadasha Manjira Kabhira Sheshaha is not there in my book. So shall I write it down? Or? You may write it down, or you please follow the versions, the scripts which we have given you in the website. Okay. There are PDFs which have been put up in 6 languages. So you may follow. Okay. Where do I find it? Please go to our website, sanskritfromhome.org. Under course content of Bhaja Govindam, you will be able to find it. Okay. Because my, according to my book, the Agre one is number 16. So if I include one, it will be 17. Now, how I don't know how I'm getting, how it is 18 here. I don't know which one. There must be one more which is missing there. Mostly in the beginning itself, we had Artham and Artham that might have come later in your text. So please follow the versions which we have given. Correct. Artham and Artham is not there in my book. Yes, it should have come in the end. It should be in the last. Okay, okay. Thank you. Ram. Okay. Yugala. हरि ओम राम राम. नमस्ते. Yes. चुबुक और चिबुक किमन्तरम् अत्र? अन्तरं किमपि नास्ति, तत्र समीचीनमेव प्रयोगं. चिबुक अथवा चुबुक द्वयोः अर्थः समीचीनं, तत्र एकमेव. द्वयोः उपयोगम् अर्थं किं? चिबुक इत्यर्थे अत्र
चिन् इत्यर्थ। अच्छा चिन फेस मतलब जो कि गाल गाल हाँ, हम्म so it is the same meaning, both are the same. अस्तु Chubuka, both are same, so it can be आम्, used. धन्यवाद। हेमलता। नमो नमः आचार्य। नमस्ते। न न वदामि न वदामि जातन या जातः नैव अवगतं भवत्याः सन्देहः। how do we pronounce the na? Is it na jatan jatan thana Tundam nakara. So the last nakara letter in the tavarga is na. Tatha da na. That na should be told. Jatan tundam. nakara vadami va Na tata da na. na Tatha da na iti na. Ha. Na naiva na. na Jatan. na धन्यवाद। धन्यवाद। Okay. Hope all the doubts are cleared. I think there are some. It sounds like one hihi. It is one hihi. It has to sound one hihi. It is not vahnihi. Please do not tell that way. It is one hihi. Agni. Agni vanhi. Okay. Jayashree. Mahodaya, one he, but after that it is prishte, so it becomes fur, right? Agre one. One hif prishte. Correct, no? One hif prishte. That if should not be very evident. It can be that it can just be a sound coming out of Correct. in between the two lips. Correct. One hif prishte bhanu. Correct. That can be very, very subtle. Yeah, sure. Thanks. Okay. We will end for today. Dhanyavada sarvebhyah sarvabhyah. Swasti prajabhyah paripalayantam न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। राम राम।